ततः शङ्काश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत्। ततः शङ्काश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत्। ततः शङ्काश्च भैर्यश्च ततः शङ्काश्च भैर्यश्च ततः शङ्काश्च भैर्यश्च शङ्काश्च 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 भैर्यश्च भैर्यश्च ततः शङ्काश्च भैर्यश्च ततः शङ्काश्च भैर्यश्च ततः शङ्काश्च भैर्यश्च पणवानकगोमुखाः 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 कगोमुखाः कगोमुखाः पणवानकगोमुखाः पणवानकगोमुखाः पणवानकगोमुखाः। ततः शङ्काश्च भैर्यश्च पणवानकगोमुखाः ततः शङ्काश्च भैर्यश्च पणवानकगोमुखाः ततः शङ्काश्च भैर्यश्च पणवानकगोमुखाः। सहसैवाभ्यहन्यन्त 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 सहसैवाभ्य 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 हन्यन्त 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 सहसैवाभ्यहन्यन्त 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 सशब्दस्तु मुलोऽभवत् सशब्दस्तु मुलोऽभवत् सशब्दस्तु मुलोऽभवत्। सशब्द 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 स्तुमुलोऽभवत् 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 सशब्दस्तु मुलोऽभवत् सशब्दस्तु मुलोऽभवत् सशब्दस्तु मुलोऽभवत्। सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत्। ततः शङ्काश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत्। ततः शङ्काश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत्।